कल्पोत्थायमनल्पगृह भरीषे चित्वार कल्पे श्रुति संचोदित कृतिकत्या कृतिर्यमिति फल भरवेक्ष संशोध्यान्तरमित्थं सृष्टावासीनं सममात्मानं चेतश्चिन्तयदेशिकमाद्यमनाधारं कुर्वधारं वेदावेदितविज्ञानं गुरुवारा चेतसि निश्चेद्य ब्रह्मात्मैक्यमवेद्य न किम् तस्मात् परतरमवभूय ब्रह्मेदं व्यपरोक्षम् कृत्वा ब्रह्मीभावमवातुं रे चेतश्चिन्तयदेशिगमागमनाधारं कुवरा शालङ्कृतवटमूलं वरषागूलादिनकृतचेलम् ध्यालोद्वलयितचूडालं करसं कलिताक्षगुणी बालम् ध्यानामीलितनयनं बालमुपान्तस्थितजरृषि दक्षिण सखौ कृत वा दक्षिणहरिदभिमुख सुखम् भद्रासन जुषमुज्ज्वल वपुषम् ऋषरथ निज जन जन माया